श्रीरामस्तोत्रशतनामस्तोत्रम्। श्रीरामो रामभद्रश्च रामचन्द्रश्च शाश्वतः। राजीवलोचन श्रीमान् राजेन्द्रो रघुपुङ्गवः। जानकीवल्लभो जयित्रो जितामित्रो जनार्दनः। विश्वामित्रप्रियो दान्तः शरणत्राणतत्परः। वालिप्रमथनो वाग्मी सत्यवाक् सत्यविक्रमः। सत्यव्रतो व्रतधरः सदा हनुमदाश्रितः। कौसल्येयखरध्वंसी विराधवधपण्डितः। विभीषणपरित्राता हरकोदण्डखण्डनः। सप्ततालप्रभेता च दशग्रीवशिरोहरः। जामदग्न्यमहादर्पदलनस्तातकान्तकः। वेदान्तसारो वेदात्मा भररोगस्य भेषजम्। दूषणत्रिशिरोहन्ता त्रिमूर्तिस्त्रिगुणात्मकः। त्रिविक्रमस्त्रिलोकात्मा पुण्यचारित्रकीर्तनः। त्रिलोकरक्षको धन्वी दण्डकारण्यकर्षणः। अहल्याशापशमनः पितृभक्तो वरप्रदः। जितेन्द्रियो जितक्रोधो जितावद्यो जगद्गुरुः। वृक्षवानरसङ्घाती चित्रकूटसमाश्रयः। जयन्तत्राणवरदा सुमित्रा पुत्रसेवितः। सर्वदेवादिदेवच्च मृतवानरजीवनः। मायामरीचहन्ता च महादेवो महाभुजः। सर्वदेवस्तुतः सौम्यो ब्रह्मण्यो मुनिसंस्तुतः। महायोगी महोदारः सुग्रीवेप्सितराज्यदः। सर्वपुण्याधिकफलः श्रुतः सर्वाघनाशनः। आदिपुरुषः परमपुरुषो महापुरुष एव च। पुण्योदयोदयासारः पुराणपुरुषोत्तमः। स्मितवक्तोऽमिताभाषी पूर्वभासी स राघवः। अनन्तगुणगम्भीरो धीरोत्तमगुणोत्तमः। मायामानुषचारित्रो महादेवादिपूजितः। सेतुकृज्जितवारासिः सर्वतीर्थमयो हरिः। श्यामाङ्गः सुन्दरः शूरः पीतवासाधनुद्धरः। सर्वयज्ञाधिपो यज्वा जरामरणवर्जितः। शिवलिङ्गप्रतिष्ठाता सर्वावगुणवर्जितः। परमात्मा परं ब्रह्म सच्चिदानन्दविग्रहः। परं ज्योतिः परं धाम पराकाशः परात्परः। परेशः पारगः पारः सर्वदेवात्मकः परः। एवं श्रीरामचन्द्रस्य नाम्नमस्तोत्तरशतम्। इति श्रीरामाष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्।